पावमन्मभिः अग्ने दक्षैः पुनाहिमा येन देवा अपुनत येनापो दिव्यङ्कषः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानीरध्येति ऋषिभिः संभृतगं रसं सर्पगं सपूतमश्नाति स्वदितं मातरिश्वना पावमानीर्यो अध्येति ऋषिभिः संभृतगं रसं तस्मै सरस्वती दुहे क्षीरगं सर्पिर्मधूदकं पावमाने स्वस्त्ययनेः सुदुघाहि पयस्वतीः ऋषिभिः संभृतो रसः ब्राह्मणेष्वमृतगं हितं पावमानेर्दिशन्तु नः इमं लोकमथो अमुं कामान् समर्थयन्तु नः देवीर्देवै समाभृताः पावमाने स्वस्त्ययनेः सुदुघाहि घृतश्च्युतः ऋषिभिः संभृतो रसः ब्राह्मणेष्वमृतगं हितं येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु माम् प्राजापत्यं पवित्रं शतोद्यामगं हिरण्मयम् तेन ब्रह्मविदो वयं पूतं ब्रह्म पुनीमहे इन्द्रः सुनीते सहमा पुनातो सोमः स्वस्त्या वरुणः समीच्या यमो राजा प्रवृणाभिः पुनातु मा जातवेदा मोर्जयन्त्या पुनातो भूर्भुवः सुवः तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजम् शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः। व्रतञ्च श्रद्धाञ्चापे मे धेत्वा दीक्षितो अहम् यत्र ब्रह्म च क्षत्रं च सम्यं च उचरतः सः तल्लोकं पुण्यं प्रज्ञेशं यत्र देवा सहाग्निनाः यत्रेन्द्रश्च वायुश्च सम्यं च उचरतः सः तल्लोकं पुण्यं प्रज्ञेशं यत्र सेदिर्न विद्यते अग्नेषुनात् अग्नेषुः पृच्छतां परोषापरो गन्धस्ते सोममवधो मदाय रसो अच्युतः सिञ्चन्ते परे सिञ्चन्त्युत्सञ्चन्ते पुनन्ते च सुराये बभ्रुवै मदे किन्त्वा वदते किन्त्वः धानावन्दङ्करम्भिणमपूपवन्दमुग्धिनम् इन्द्रप्रातर्जोषस्वनः बृहदिन्द्राय गायतमरोतो वृत्रहन्त माम् येन ज्योतिरजनयं वृथो देवं देवाय जाग्रवे अध्वार्यो अद्रेभ्यः सुतज्ञ सोमं पवित्र आनया पुनेहेन्द्राय पातवे यो भूतानामधिपतिर्यस्मिन् लोका अधिश्रुताः
यैषे महतो महाज्ञस्तेन गृह्णामि त्वामहं मये गृह्णामि त्वामहम् उपयामगृहेतोऽस्यश्वेभ्यां वेषते योनिर्माद्येभ्यां त्वा उपयामगृहेतोऽस्यश्वेभ्यां त्वा सरस्वत्यै पेम्रायत्वा सूत्राम्ने येषते योनिरश्वेभ्यां त्वा सरस्वत्यै पेम्रायत्वा सूत्राम्ने प्राणपामे अपानपाश्चक्षुष्प श्रोत्रपाश्च मे वाचो मे विश्वभेषजो मनसोऽसि विलायकः अश्विना कृतस्य ते सरस्वती कृतस्य इन्द्रेण सूत्राम्ना कृतस्य उपाहोदस्य भक्षयामि समेध इन्द्र उषसा मनेः के पुरोरुचा पूर्वकृद्वावृधानः प्रभर्देवैस्त्रघ्नशता वज्रा बाहुर्जघान वृत्रं विदुराववर नरोषज्ञसः प्रतिशोरो मिमानस्तनो नप प्रत्ययज्ञस्य धामा गोभर्वपवान् मधो न समञ्जन् हिरण्यैश्चन्द्रे याजते प्रजेताः एळुतो देवैर्हरे वां अभिष्टिरा युक्पानो हविषा शब्दमानः पुरन्दरो गोत्रभिर्वज्रा बाहुरायात् यज्ञमुपनो जुषाणः जुषाण बर्हिर्हरे वान्न इन्द्रः प्राचेनज्ञ सेदत्प्रतिशा पृथिव्याः पुरुप्रथाः प्रथमानज्ञ स्यो नमादित्यै रक्तं वसोभिः सजोषाः इन्द्रं दुरः कवश्यो धावमाना वृषाणयन्त जनाय स्वपत्नेः द्वारो देवेरभितो विश्रायन्ताग् सुवीरा वीरं प्रथमानामभ्ये उषासा नक्ता बृहति बृहन्तं पयस्वती सुदुघ्रेशोरमिन्द्रम् तन्तं ततं पेषसा संवयन्ते देवानां देवं यजतस्वरुक्मे देव्यामिमाः नामनोषः पुरुत्रा होतारा इन्द्रं प्रथमा सुवाचा मूर्धन्यज्ञस्य मधो न दधाना प्राचीनं ज्योतिर्हविषा वृद्धातः तिस्रो देवैर्बर्हिरेषा वर्धमाना इन्द्रं जुषाणा जनयो न पत्नेः अच्छिन्नन्तं त्वं पयसा सरस्वतीला देवे भारते विश्वतोर्तेः त्वाष्टादधच्छुष्ममिन्द्राय वृष्णपाको चष्टुर्यशसे पुरोणे वृषाय जन्वृषाणां भोरेरेता मूर्धन्यज्ञस्य समानक्त्वदेवान् वनस्पतिरवसृष्टो नपाशेस्मन्याः समञ्जञ्छमितान देवः इन्द्रस्य हव्यैर्जठरं वृणानस्वदाति यज्ञं मधोना घृतेन तोकानामिन्दं प्रतिशोर इन्द्रो वृषायमानो वृषभस्तोराषाड् घृतपृषा मनसा मोदमानो स्वाहा देवा अमृता मादयन्ताम्
आयात्मिन्द्रो वास उपानयेह स्तुतः साधमादस्तु सोराः आयात्मिन्द्रो वास उपानयेह स्तुतः साधमादस्तु सोराः वावृधानस्तवेषेर्यस्य पूर्वेर्द्योर्नक्षत्रमभिभूति पुष्यात् आन इन्द्रो दुराधान आसादभिष्टिकृतवसे यासदुग्रः ओज्येष्ठभर्नृपतर्वज्रबाहुः सङ्गे समत्सोतुर्वणः प्रतन्योन् आन इन्द्रो हरेभर्यात्पच्छार्वाचेनो वसे राधासे च तिष्ठाति वज्री मघवा विरप्षेमै यज्ञमनो नो वाजासातो प्रातरमिन्द्रमभितार इन्द्रज्ञ हवे हवे सुहवज्ञ शोरमिन्द्रम् ह्वयामि शक्रं पुरोहतमिन्द्रज्ञ स्वस्तिनो मघवा धात्मिन्द्रः इन्द्रसूत्रामास्पवां अवोभिस्वमृळिको भवतु विश्ववेदः बाधतां वेषो अभयं गृणोतु सुवीर्यस्य पतयस्यामा तस्य वयज्ञसो मतौ यज्ञयस्यापे भद्रे सौमनसे स्यामा ससूत्रामास्ववां इन्द्रो अस्मे आराचिद्वेषस्तनुतर्यो योत् आमन्द्रैरिन्द्र हरेभर्याहि मयूररोमभिः मा त्वा केचिन्नियमन्मिन्न पाशिनोति धन्वे वदां इहि ये वेदिन्द्रं वृषणं वज्रबाहुं वसिष्ठासो अभ्यर्च्यन्त्यर्कैः स नस्तुतो वीरवध्वा दुगोमद्यो यं पात स्वस्तिभिः सदा नः समेद्धो अग्निरश्विना तप्तो घर्मो विराट् सुतः दुहे धेनुः सरस्वते सोमज्ञ शुक्रमिहेन्द्रियम् तानोपाभिषजा सुतेष्विनो भा सरस्वती मध्वारजाज्ञसेन्द्रियमिन्द्राय पथिभर्वहान् इन्द्रायेन्दुज्ञ सरस्वते नराशज्ञसेन नग्नहुम् अधातामश्विना मधो भेषजं भिषजा सुते आजुह्वाना सरस्वतीन्द्रायेन्द्रियाणि वीर्यम् इलाभिरश्विना युषज्ञ समोर्जज्ञ प्रयिन्दधुः अश्विना नमोच सुतज्ञ सोमज्ञ शुक्रं परिश्रुता सरस्वती तमा भारत्पर्हिषेन्द्राय पातवे कवश्यो न व्यचस्वतिरश्मिभ्यान्नरो कवश्यो न व्यचस्वतिरश्मिभ्यान्नदुरो दिशः इन्द्रो न रोदसी उभे दुहे कामान् सरस्वती उषासा नक्तमश्विना दिवेन्द्रज्ञ सायमिन्द्रियैः सञ्जानने सुपेशसा समञ्जाते सरस्वत्या
पातन्नो अश्विना दिवा पाहि नक्तज्ञ सरस्वती देव्या होताराभिषजा पातमिन्द्रज्ञ सचा सुते तिस्रस्त्रेधा सरस्वत्यश्विना भारतीला तीव्रं परिश्रुता सोममिन्द्राय सुषुर्मदम् अश्विना भेषजं मधुभेषजन्नः सरस्वती इन्द्रे त्वष्टा यशश्रियज्ञ रोपज्ञ रोपमधु सुते रुदथेन्द्रो वनस्पतिशमानः पारिश्रुता कीलाल्लमश्विभ्यां मधुदुहे धेनुः सरस्वती गोभिर्न सोममश्विनामासरेण परिश्रुता समाधातज्ञ सरस्वत्या स्वाहेन्द्रे सुतं मधु अश्विना हविरिन्द्रियन्नमोचर्धिया सरस्वती आशुक्रमासुरात्वसो मघमिन्द्राय जभ्रिरे यमश्विना सरस्वते हविषेन्द्रमवर्धयन् स बिभेद बलं मघन्नमोचा आसुरे स च तमिन्द्रं पशवः स चाश्विनो भा सरस्वती दधाना अभ्यानोषत हविषा यज्ञ इन्द्रियैः इन्द्र इन्द्रियं दधुः सविता वरुणो भगः ससुत्रामा हविष्पातिर्यजमानाय सच्चता सविता वरुणो दधत्यजमानाय दासुषे आदत्त नमो जर्पसो सूत्रामा बलमिन्द्रियं परो नक्षत्रमिन्द्रियं भगेन सविता श्रियं सूत्रामा यशसा बलं दधाना यज्ञमाशता अश्विना गोभिरिन्द्रियमश्वेभिर्वीर्यं बलम् हविषेन्द्रज्ञ सरस्वती यजमानमवर्धयन् तानासत्या सुपेशसा हिरण्यवर्तने नरा सरस्वती हविष्मतेन्द्रकर्मसु नोवता ताभिषजा सुकर्मणा सा सुदुर्गा सरस्वती सवृत्रः शतक्रतुरिन्द्राय दधुरिन्द्रियं यवज्ञसुरामश्विना नमोचा असुरे स च पिपाडा सरस्वती इन्द्रं कर्म स्वावता पुत्रमेव पितरा अश्विनो भेन्द्रवथः काव्यैर्दग्सनाभिः यत्स्वरामं व्यपेपश्चेभिः सरस्वती त्वमघवन्नभिष्णक् यस्मिन्नश्वासर्षभासा उक्षणो वक्षामेषा अवसृष्टा स आहूताः कीलालपे सोमपृष्ठाय वेधसे हृदा मतिञ्जनयचारो मग्नये अहाव्यग्ने हविरास्येते शुचे वघृतं चम्बीव सोमाः वाजसनिज्ञरयमस्मे सुवेरं प्रशस्तं धेहि यशसं बृहन्तम् अश्विना तेजसा चक्षुः प्राणेन सरस्वती वीर्यम् वाचेन्द्रो बलेनेन्द्राय दधुरिन्द्रियम्
गोमदोषुणा सत्याश्वापत्यादमश्विना कर्ते रुद्रा नृपायम् न यत्परो नान्तर आदधर्षद्वृषन्वसो दुःशज्ञसोमर्त्यो रिपुः तान आवोह्लमश्विना रयं पिशङ्गसन्दृशम् धृष्ट्या परिभोभिदम् पावकानः सरस्वते वाजभर्वाजिने पदे यज्ञं बाष्पधिया वासः तोदयित्रे सोनृतानां चेतन्ति स्वमतीनां यज्ञं दध्ये सरस्वती महो अर्णः सरस्वते प्रचेदयति केतुना धियो विश्वा विराजते इन्द्राया हि चित्रभानो सुता इमे त्वायवाः अन्वेभिस्तना पोतासाः इन्द्राया हि धियेषितो विप्रज्योतस्सुता वादः उपब्रह्माणि वाग्गताः इन्द्राया हि तोतो जान उपब्रह्माणि हरिवः सुते दधिष्वनश्चनाः अश्विना पिबता मधुसरस्वत्या सजोषसा इन्द्रसूत्रमा वृत्रः युषन्दाग्नसौम्यं मधु इमं मे वरुणश्रुधि हवमद्या च मृळया त्वामवस्वराजागे तत्त्वायामे ब्रह्मणा वन्दमानस्तदोषास्ते यजमानो हविर्भिः अहेळमानो वरुणेह बोध्युरोषज्ञ समान आयुः प्रमोषे वन्नोः अग्ने वरुणस्य विद्वान् देवस्य हेळो अवयासि श्रेष्ठाः यज्येष्ठो वह्ने तमश्रोषोचानो विश्वात् वेषाग्नसे प्रमोमध्यस्मत् तत्वन्नो अग्ने तमो भावोते नेदिष्ठो अस्या उषसो व्योष्टौ अवायक्ष्वनो वरुणज्ञरराहणो वेहि मृळिकज्ञ सुहवो न एधि महे मोषमातरज्ञ सुव्रतानामृतस्य पत्नी मवासे हुवेमा त्ववेक्षत्रामचरं देमुरोचेज्ञ सुशर्माः नमदितिज्ञ सुप्रणेतिम् दैवेन्नावज्ञस्वरित्रामनागसमस्रावन्ते मारोहे मा स्वस्तये सुनावमारोहे यमस्रावन्ते मनागसम् शतारित्राज्ञस्वस्तये आनो मित्रावरुणा घृतेर्गव्योदिमुक्षतम् मध्वारजाग्यसे सुक्रतु प्रभावासि श्रुतं जीवसे न आनो गव्योदिमुक्षतं घृतेन आमाजन आमाजने श्रवयतैव न श्रुतं मे मित्रावरुणा वेप
शन्नो भवन्तु वाजिनो हवेषु देवतातामितद्रावस्वर्गाः जाम्भयन्तो हिम्रगज्ञरक्षाज्ञसिसनेम्यश्मद्यूय मह्नमीवोः तेनो अर्वन्तो हवनश्रुतो हवं विश्वे शृण्वन्तु वाजिनो मितद्रवः सहस्रसा मेधसा ता इवत्मना महोय धनज्ञ समेधेषु जभ्रिरे वाजे वाजे पदवाजिनो नो धनेषु विप्रा अमृतार्दज्ञा अस्य मध्वः पिबतमादयध्वं तृप्तायाद पथिभिर्देवयानैः समेद्धो अग्निः समेधासु समेद्धो वरेण्यः गायत्रे छन्द इन्द्रियन्त्र्यवर्गोर्वयो दधुः तनो न पाच्छुचो रतस्तनोपाश्च सरस्वती उष्ण्यः छन्द इन्द्रियन्दित्यवाड् गौर्वयो दधुः ऋलाभिरग्निरेढ्यः सोमो देवो अमर्त्यः अनुष्टुप्छन्द इन्द्रियं पञ्चाभिर्गौर्वयो दधुः गोबर्हिरग्निः पोषण्वांस्तेर्नबार्हिरमर्त्यः बृहते छन्द इन्द्रियन्त्रे वत्सो गौर्वयो दधुः दुरो देवेर्दिशो महेर्ब्रह्मा देवो बृहस्पतिः पङ्क्तिं छन्द इहेन्द्रियं दुर्यवाड् गौर्वयो दधुः उषे यह्वे सुपेशसा विश्वे देवा अमर्त्याः द्रष्टच्छन्द इहेन्द्रियं पष्ठवाड् गौर्वयो दधुः देव्याः ताराभिषजेन्द्रेण सयुजा युजा जगते छन्द इन्द्रियमनड्वान् गौर्वयो दधुः तिस्रगिला सरस्वते भारते मरुतो विशाः विराट् छन्द इहेन्द्रियं धेनुर्गौर्न वयो दधुः त्वष्टातुरेपो अद्भुत इन्द्राग्ने पुष्टिवर्धना द्विपदच्छन्द इन्द्रियमुक्षा गौर्नवयो दधुः शमितनो वनस्पतिः सविता प्रासुवन्भगम् ककुप्छन्द इहेन्द्रियं वशावेहत्वयो दधुः स्वाहा यज्ञं वरुणस्वक्षत्रो भेषजङ्करत् अतिच्छन्द इन्द्रियं बृहदृषभो गौर्वयो दधुः वसन्तेन ऋतुना देवा वसवस्त्रव्रतास्तुताः कथं तरेण तेजसा कविरिन्द्रेवयो दधुः ग्रीष्मेण ऋतुना देवा रुद्राः पञ्चदशे स्तुताः बृहता यशसा हविरिन्द्रेवयो दधुः बृहता यशसा बलज्ञ हविरिन्द्रेवयो दधुः
वर्षाभरतुनादित्यास्तोमे सप्तदशे स्तुताः वैरूपेण विशौजसा हविरिन्द्रेवयो दधुः शारदेन ऋतुना देवा एकविघ्नशर्भवस्तुताः वैराजेन श्रिया श्रियज्ञ हविरिन्द्रेवयो दधुः हेमन्तेन ऋतुना देवास्त्रीणवे मरुतस्तुताः बलेन शक्परे सह हविरिन्द्रेवयो दधुः शैशिरेण ऋतुना देवास्त्रयस्त्रिग्श मृतास्तुताः सत्येन रेवते क्षत्रज्ञ हविरिन्द्रेवयो दधुः होता यक्षत्समिधाग्निमिलस्पादेष्विनेन्द्रज्ञ सरस्वती मजोधूम्रो न गोधो मयक्पुबाले भेषजं मधु षष्पैर्न तेज इन्द्रियं पयस्वमः परिश्रुता घृतं मधुव्यन्वाज्यस्य होतर्यजा होता यक्षत्तनो न पात् सरस्वतीमभिर्मेषो न भेषजं पथा मधुमता भरन्नश्विनेन्द्राय वीर्यम् बदरेरुपवागाभिर्भेषजन्तोक्ताभ्यः पयस्वमः परिश्रुता घृतं मधुव्यन्वाज्यस्य होतर्यजा होतायक्षन्नराशज्ञसन्ननग्नहुम्पतिज्ञ सुराय भेषजं मेषः सरस्वती विषग्रथो न चन्द्र्यश्विनोर्वपा इन्द्रस्य वीर्यम् बदरेरुपवागाभिर्भेषजन्तोक्माभ्यः पयस्वमः परिश्रुता घृतं मधुव्यन्वाज्यस्य होतर्यजा होता यक्षदिलेलित आजुह्वनः सरस्वतीमिन्द्रम् बलेन वर्धयन् वृषभेण गवेन्द्रियमश्विनेन्द्राय भेषजम् यवैकर्कन्धोभिर्मधुलाजैर्नमासारं पयस्वमः परिश्रुता घृतं मधुव्यन्वाज्यस्य होतर्यजा होता यक्षद्बर्हिरोर्णं मृदा विषङ्ना सत्या विषजाश्विना सरस्वतीमिन्द्रज्ञ होता यक्षद्बर्हिरोर्णं मृदा विषङ्ना सत्या विषजाश्विनाश्व शिशुमते विषग्धेनुः सरस्वते विषक् दुह इन्द्राय भेषजं पयस्वमः परिश्रुता घृतं मधुव्यन्वाज्यस्य होतर्यजा होता यक्षद्दुरोदिशः कवश्यो न व्यचस्वति रश्म्यभ्यः न दुरोदिश इन्द्रो न रोदसी दुघे दुहे धेनुः सरस्वत्यश्विनेन्द्राय भेषजम् शुक्रन्न ज्योतिरिन्द्रियं पयस्वमः परिश्रुता घृतं मधुव्यन्वाज्यस्य होतर्यजा होता यक्षत्सुपेशसोषेण दिवाश्विना समञ्जाते सरस्वत्या त्विषिमिन्द्रे न भेषजम्
शेनो नरजसा हविर्हृदा श्रिया नमास रम्भय सोमः परिश्रुतः घृतं मधुव्यन्द्वा यस्य होतर्यजा होता यक्षत्सुपेश सोषेण क्वन्दिवाश्विना समञ्जाते सरस्वत्यात्विषिमिन्द्रेण भेषजाम् शेनो नरजसा हृदा श्रिया नमस रम्भय सोमः परिश्रुता घृतं मधुव्यन्द्वाजस्य होतर्यजा होता यक्षद्दैव्या होतारा विषजाश्विनेन्द्रन्न जागृविदिवानक्तन्न भेषजैः सोषज्ञ सरस्वती भिषगिन्द्राय दुह इन्द्रियं वय सोमः परिश्रुता घृतं मधुव्यन्द्वाजस्य होतर्यजा होता यक्षद्दैव्या होताराभिषजाश्विनेन्द्रन्न जागृविदिवानक्तन्न भेषजैः सोषज्ञ सरस्वते भिषक्सीसेन दुह इन्द्रियं पयस्वामः परिश्रुता घृतं मधुव्यन्द्वाजस्य होतर्यजा होता यक्षतिस्रो देवेर्नभेषजन्त्रयस्त्रधात वोपसो रूपमिन्द्रे हिरण्यय मश्विनेळो न भारते वाचा सरस्वती मह इन्द्राय दुह इन्द्रियं पयस्वामः परिश्रुता घृतं मधुव्यन्द्वाजस्य होतर्यजा होता यक्षत्सुरेत समृषभन्नर्यापसन्वष्टारमिन्द्र मश्विनाभिषजन्न सरस्वती मोजो न ज्योतिरिन्द्रियं प्रको नरभसोऽभिषक् यशस्वराया भेषजग्श्रिया नमासारं पयस्वामः परिश्रुता घृतं मधुव्यन्द्वाजस्य होतर्यजा होता यक्षद्वनस्पतिर्गशमितारगशतक्रतं भीमन्नमन्योग्यराजानं व्याघ्रन्नम साश्विना भामज्ञ सरस्वती भिषगिन्द्राय दुह इन्द्रियं पयस्वामः परिश्रुता घृतं मधुव्यन्द्वाजस्य होतर्यजा होता यक्षदग्निग्स्वाहाजस्य स्तोकानाग स्वाहा मेधसां पृथक् स्वाहाच्छागमश्वेभ्याग स्वाहा मेषज्ञ सरस्वत्यै स्वाहा ऋषभमिन्द्राय सिंहाय सहस इन्द्रियज्ञ स्वाहाग्निर्नभेषजज्ञ स्वाहा सोममिन्द्रियम् स्वाहेन्द्रज्ञ सुत्रामाणज्ञ सवितारं वरुणं विषजां पतिज्ञ स्वाहा वनस्पतिं प्रियं पाथो न भेषजाम् स्वाहा देवा आज्यपाजोषाणो अग्निर्भेषजं पयस्वामः परिश्रुता घृतं मधुव्यन्द्वाजस्य होतर्यजा यः अवान्तरदीक्षामित्यवान्तरदीक्षाम् उपैतीत्युपएति भ्रातृव्याभिभूत्या इति भ्रातृव्या अभिभूत्यै भवति आत्मना आपरेति अस्य भ्रातृव्यः भवति आत्मानम् एव दीक्षया आपाति प्रजामिति प्राजा
अवान्तरदीक्षयेत्यवान्तरदीक्षया सन्तरामिति संतराम् मेखलां समायच्छत इति सम् आयच्छते प्रजेति प्राजाहि आत्मनः अन्तरतरेत्यन्तरातर तप्तव्रत इति तप्ता व्रतः भवति मदन्तीभिः मार्जयते निरितिः अग्निः शीतेनावायति समिध्या इति सम् इध्यैयाते अग्ने रुद्रिया तनूः इति आह स्वया एव एनत् देवतया व्रतयति सयोनित्वायेति सयोनित्वाया शान्त्यै तेषाम् असुराणां तिस्रः पुरः आसन् अयस्मयी अवमा अथ रजता अथ हरिणी ताः देवाः जेतुं न अशक्नुवन् ताः उपसदेत्युपासदा एव अजिगीषन् तस्मात् आहुः यः च एवं वेद यः च न उपसदेत्युपासदा वै महापुरमिति महापुरं जयन्ति इति ते इषुं समिति अकुर्वत अग्निम् अनीकं सोमं शल्यं विष्णुं तेजनं ते अब्रुवन् कः इमाम् असिष्यति इति रुद्रः इति अब्रुवन् रुद्रः वै क्रूरः सः अस्यतु इति सः अब्रवीत् वरं वृणै अहम् एव पशूनाम् अधिपतिरित्यधिपतिः असानि इति तस्मात् रुद्रः पशूनाम् अधिपतिरित्यधिपतिः तां रुद्रः अवेति असृजत् सः तिस्रः पुरः भित्त्वा एभ्यः लोकेभ्यः असुरान् प्रेति अनुदत यत् उपसद इत्युपासदः उपसद्यन्त इत्युपासद्यन्ते एन अन्या आहुतिमित्याहुतिं पुरस्तात् जुहुयात् यत् अन्याम् आहुतिमित्याहुतिं पुरस्तात् जुहुयात् अन्यत् मुखं कुर्यात् सुर्वेण आघारमित्याघारम् एति घारयति यज्ञस्य प्रज्ञा अत्या इति प्राज्ञात्यै पराङ् अतिक्रम्येत्यतिक्रम्य जुहोति पराचः एव एभ्यः लोकेभ्यः यजमानः भ्रातृव्यान् प्रेति नुदते पुनः अत्याक्रम्येत्यति आक्रम्य उपसदमित्युपासदं जुहोति प्रणुद्येति प्रानुद्य एव लोके एभ्यः लोकेभ्यः भ्रातृव्यान् जित्वा भ्रातृव्यलोकमिति भ्रातृव्यलोकम् अभ्यारोहतीत्यभि आरोहति देवाः वै याः प्रातः उपसद इत्युपासदः उपासीदन्नित्युपासीदन् अह्नः ताभिः असुरान् प्रेति अनुदन्तायाः सायं रात्रियै ताभिः यत् सायं प्रातरिति सायं प्रातः उपसद इत्युपासदः उपसद्यन्त इत्युपासद्यन्ते अहोरात्राभ्यामित्यहः रात्राभ्याम् एव तत् यजमानः भ्रातृव्यान् प्रेति नुदते याः प्रातः याज्याः स्युः ताः सायं पुरोऽनुवाक्या इति पुरः अनुवाक्याः कुर्यात् अयातयामत्वायेत्ययातयामात्वाय तिस्रः उपसद इत्युपासदः उपेति एति त्रयः इमे लोकाः इमान् एव लोकान् प्रीणाति षट् समिति पद्यन्ते षट् वै ऋतवः ऋतून् एव प्रीणाति द्वादश अहीने सोमे उपेति एति द्वादशा मासाः संवत्सर इति संवत्सरः संवत्सरमिति संवत्सरम् एव प्रीणाति चतुर्विंशतिरिति चतुर्विंशतिः समिति पद्यन्ते चतुर्विंशतिरिति चतुर्विंशतिः अर्धमासा इत्यर्धमासाः अर्धमासानित्यर्धमासान् एव प्रीणाति आरा अग्रामित्यारा अग्रा अवान्तरति यः कामयेत अस्मिन् मे लोके अर्धुकं स्यात् इति एकम् अग्रे अथ द्वौ अथ त्रीन् अथ चतुरः एषा वै
आराग्रेत्यार अग्र अवान्तर दीक्षेत्यवान्तर दीक्षा अस्मिन् एव अस्मै लोके अर्धुकं भवति संज्ञानं विज्ञानं प्रज्ञानं जानदभिजानत् संकल्पमानं प्रकल्पमानमुपकल्पमानमुपक्लृप्तं क्लृप्तं श्रेयोवसीय आयत् सम्भूतं भूतं चित्रः केतुः प्रभानाभात् सम्भाद् ज्योतिष्मागस्तेजस्वानातपग्गस्तपन्नभितपन् रोचनो रोचमानः शोभनः शोभमानः कल्याणः। जयलक्ष्मी वरलक्ष्मी जयलक्ष्मी वरलक्ष्मी संग्राम वीरलक्ष्मी जयलक्ष्मी वरलक्ष्मी संग्राम वीरलक्ष्मी जयलक्ष्मी वरलक्ष्मी संग्राम वीरलक्ष्मी प्रियुरालवै हरिकी बेरसितिवम्मा अम्मा जयलक्ष्मी वरलक्ष्मी संग्राम वीरलक्ष्मी प्रियुरालवै हरिकी बेरसितिवम्मा अम्मा जयलक्ष्मी वरलक्ष्मी संग्राम वीरलक्ष्मी प्रियुरालवै हरिकी बेरसितिवम्मा పాలజల నిధిలోని పసనైన మీగడ పాలజల నిధిలోని పసనైన మీగడ పాలజల నిధిలోని పసనైన మీగడ మేలిమి తామిరలోని మిన్సువాసన పాలజల నిధిలోని పసనైన మీగడ మేలిమి తామిరలోని మిన్సువాసన నీలవర్ణునురముపై నిండిన నిధానమవై నీలవర్ణునురముపై నిండిన నిధానమవై ఏలేవు లోకములు మమ్మేలవమ్మా ఏలేవు
లక్ష్మి సంగ్రామ వీరలక్ష్మి ప్రియురాలవై హరికి బెరసితివమ్మా परो वरीयसीमिति परः वरीयसी इम् अवान्तर दीक्षामित्यवान्तर दीक्षाम् उपेति इयात् यः कामयेत अमुष्मिन् मे लोके अर्धुकं स्यात् इति चतुरः अग्रे अथ त्रीन् अथ द्वौ अथ एकम् एषा वै परो वरीयसीति परः वरीयसी अवान्तर दीक्षेत्यवान्तर दीक्षा अमुष्मिन् एव अस्मै लोके अर्धुकं भवति सुवर्गमिति सुवहागं वै एते लोकं यन्ति सुवर्गमिति सुवहागं वै एते लोकं यन्ति ये उपसद इत्युपासदः उपयन्तीत्युपायन्ति तेषाम् यः उन्नयत इत्युत नयते हीयते एवा सः न उदिति अनेषि इति सु उन्नीयमिति सु उन्नीयम् इव यः वै स्वार्थे तामिति स्वार्थ इतां यतां श्रान्तः हीयते उता सः निष्ट्याय सः वसति तस्मात् सकृत् उन्नीयेत्युत नीय न अपरम् उदिति नयेत दध्ना उदिति नयेत एतत् वै पशूनां रूपं रूपेण एव पशून् अवेति रुन्धे यज्ञः देवेभ्यः निलायता विष्णुः रूपं कृत्वा सः पृथिवीं प्रेति अविशत् तं देवाः हस्तान् सगम्रभ्येति संरभ्य ऐच्छन् तम् इन्द्रः उपर्युपरीत्युपरि उपरि अतीति अक्रामत् सः अब्रवीत् कः मा अयम् उपर्युपरीत्युपरि उपरि अतीति अक्रमीत् इति अहम् दुर्ग इति दुहुगे हन्ता इति अथ कः त्वम् इति अहम् दुर्गादिति दुहुगात् आहर्तेत्याहर्ता इति सः अब्रवीत् दुर्ग इति दुहुगे वै हन्ता अवोचथाः वराहः अयम् वाममोष इति वाममोषः सप्तानां गिरीनां परस्तात् वित्तं वेद्यम् असुराणां बिभर्ति तं जहि यदि दुर्ग इति दुहुगे हन्ता सः हन्ता असि इति ॐ यो दीक्षामतिरेचयति सप्ताहं प्रचरन्ति सप्तवैशीर्षण्याः प्राणाः प्राणादीक्षा प्राणैरेव प्राणान् दीक्षामवरुन्धे पूर्णाहुतिमुत्तमाञ्जुहोति सर्पं वै पूर्णाहुतिः सर्पमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतितिष्ठति ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा భాగ్యంబు దేవర చిత్తము మాకు పనిగా
नमो वेङ्कटेशाय नमो वेङ्कटेशाय नमो वेङ्कटेशाय नमो